ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ నమః శ్రీ సాంబ సదాశివ భుజంగ ప్రయాత స్తోత్రం హరహర మహాదేవ వల్లభుడైన శంకరుడు లయకారకుడు భక్తితో ఆర్తితో ప్రార్థిస్తే శీఘ్రంగా ఫలితాలనిచ్చే దేవుడు శ్రీ శంకరాచార్య విరచితమైన స్తోత్రాలన్నీ కూడా ఎంతో మహిమ కలవి ఈ శివ భుజంగ ప్రయాత స్తోత్రాన్ని ఏకాగ్ర చిత్తంతో పఠించిన లేదా విన్న మనము కృతార్థలం అవుతాం సాక్షాత్తు ఆ స్వామి మన కన్నుల ముందే నిలబడతాడని పెద్దల మాట శుభమస్తు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ శ్రీ సాంబ సదాశివ భుజంగ ప్రయాత స్తోత్రం कदा वा विरक्तिः कदा वा सुभक्तिः कदा वा महायोगि संसेव्यमुक्तिः हृदाकाशमध्ये सदा संवसन्तम् सदानन्दरूपं शिवं साम्बमीडे सुधीराजहंसैः सुपुण्यावतंसैः सुरश्रीसमेतैः सदा चारपूतैः अदोषैः सुरुद्राक्षभूषा विशेषै हृदी नैर्विभूत्यं गरागोज्वलाङ्गैः शिवध्यानसंसक्तशुद्धान्तरङ्गैः महाशैव पञ्चाक्षरी मन्त्रसिद्धैः चकै समुद्धिपिताधारमुख्याब्जषट्कैः हठल्लम्बिकाराजयोगप्रभावाल्लुटत्कुण्डलीव्यक्तमुक्तावकाशां सहस्रारपद्मस्थितां पारवारां सुधा माधुरीं साधुरीत्यापि बद्भिः सदानन्दकन्दैर्महायोगिवृन्दैः सदा सेव्यमानं समुजृम्भमाणम् महापुण्यपाके पुनः पुण्डरीके सदा संवसन्तं चिदानन्दरूपं तटित्पुञ्जञ्चटाजूटपाटी नटजह्नुकन्या तटिन्या समेतं महानर्घमाणिक्यकोटीरहीरा प्रभा पूरितार्धेन्दुरेखावशंसम् फणा भृण्मणि कुण्डलालोलकर्णा दर्पणाद् गण्डभागम् सुनेत्रालिकं सादरभ्रुविलासं समन्दस्मिता स्यारविन्दं पीवरां सद्वयं नीलकण्ठं महोरस्थलं सूक्ष्ममध्यप्रदेशम् दिव्यनाभिं दिव्यनाभिम् कुठारैनशाञ्छिताभ्यां कराभ्याम् मुखाब्जैः स्तुवन्तं कराब्जैर्नमन्तम् विधिम् आनयन्तं मुनिं लालयन्तं कणान् पोषयन्तं मधुक्तिर्वधन्तं गुहं चैकदन्तं करेण स्पृशन्तं महादेवमन्तर्भजेऽहं भजेऽहं सदा पार्वतीशं भजेऽहं भजेऽहं सदानन्दरूपं भजेऽहं भजेऽहं चिदानन्दरूपं भजेऽहं भजेऽहम् भुजङ्गप्रयातस्तवं साम्ब इमं ध्यानगम्यं तदेकाग्रचित्तः पठेद्यः सुभक्तः समर्थः कृतार्थः सदा तस्य साक्षात् प्रसन्नः शिवः स्यात् इति श्रीशङ्करभगवत्पादविरचितं श्रीसाम्बसदाशिवभुजङ्गप्रयातस्तोत्रम् यदक्षरपदभ्रष्टं मात्राहीनं हीनं यद्भवेत् तत्सर्वं क्षम्यतां देवा प्रसीद परमेश्वरा सर्वं श्रीसुवार्पणमस्ति